श्रीगुरुभ्यो नमः। कक्ष्याम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। दृश्यते वा? आम् दृश्यते। तर्हि एतावत्पर्यन्तं बहूनि दिनानि जातानि, कक्षा न आसीत्। किमस्माभिः चिन्तनं तत्र पूर्वं कृतमिति चेत् ए ओङ् ऐ औच् इति सूत्रं पठ्यमानमासीत्। तत्र तपर तपरपक्षविषये विचारः क्रियमाणः आसीत्। तत्र तपरः इत्यत्र किं समासः द्विधा उच्यते? तः परः यस्मात् सः यं तपरः इति, तात् परः यः सः तपरः इति वा इत्येवं पक्षद्वयं तत्र चिन्तितं। यदि पक्षद्वयं स्वीक्रियते अर्थात् तात् परः तपरः इति पक्षः यदि आश्रीयते तर्हि हृदोरप् इत्यत्र दोषः स्यात् इति दोषः दर्शितः तत्र। तदा तत्र समाधानमपि दत्तं। हृदोरपि तत्र ऋत् इति तकारः न पठितः, अपि तु सः ऋद् इति दकारः पठ्यमानः वर्तते। तस्मात् तत्र तकारः न इति कृत्वा तपरकरणमपि न। यदि तपरकरणं न तर्हि तत्कालस्य केवलं ग्रहणं न भवति, तेन च दीर्घादपि अप्रत्ययः सिद्ध्यति इति समाधानमपि दत्तम्। सम्यक् वा? एतावत् जातं खलु? एवम्। इतः परं पुनः अग्रे आक्षेपः क्रियते तत्र। अस्तु, भवद्भिः इदानीं किमुक्तं? ऋदोरप् इत्यत्र ऋत् इति दकारः वर्तते, न तकारः, एवं खलु? तर्हि तत्र दकारे किं प्रयोजनं? ऋद् इति दकारः यः भवद्भिः पठितः तस्य दकारस्य किं प्रयोजनम् इति आक्षेपः क्रियते। सम्यक् वा? किं दकारे प्रयोजनम् इति आक्षेपभाष्यं पठति अतः बहुव्रीहिवादिना इदं पृच्छ्यते। सम्यक् वा? भवन्तः ऋदोरप् इत्यत्र किं वदन्तः सन्ति? अयं दकारः न अपि तु दकारः। तर्हि दकारस्य किं प्रयोजनं तत्र इति आक्षेपे कृते अग्रे समाधानभाष्यं पठ्यते। पुनः तेषां कृते पुनः प्रत्याक्षेपः क्रियते। सम्यक् वा? पङ्क्तिं पठन्ति वा? समाधानभाष्यं नैष तकारः कस्तर्हि दकारः। आक्षेपभाष्यं किं दकारे प्रयोजनम्। अग्रे अग्रे एतावत् अवगतं खलु? ऋदोरपि तत्र सः तकारः न, तर्हि कः इति दकारः। अस्तु, तर्हि दकारे किं प्रयोजनम् इति आक्षेपः। अतः तस्य समाधानम् अग्रे दीयते। अग्रे पठन्ति वा? अग्रे प्रदीपः किल? हा आम्। किं दकारः इति हा तद् प्रतिबन्धि तत्र पश्यन्तु। प्रदीपे तदेव केवलं तावदेव उक्तम्। अयम् आक्षेपः केन क्रियमाणः इति चेत् बहुव्रीहिवादिना अयम् आक्षेपः क्रियमाणः वर्तते इत्यर्थः। तत्र बहुव्रीहिवादी चोदयति किं दकार इति। अथ किं तकारे अस्तु, अग्रे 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 आम् यदि असन्देहार्थस्तकारः दकारोऽपि अथ मुखसुखार्थस्तकारः तर्हि दकारोऽपि। इदानीं पुनः तत ये ये हा अग्रेपि किमपि पृष्टं पठनीयं वा? वा इति। न अग्रेपि न मास्तु, पठनीयं वा इति। तस्य अर्थं वदामि। अस्य अर्थं वदामि, अनन्तरम् अग्रे पठतु, अस्तु वा? इदानीम् अत्र तैः किं पृष्टं? दकारस्य किं प्रयोजनम् इति आक्षेपे कृते तेभ्यः पुनः प्रत्याक्षेपः क्रियते। भवन्तः तकारस्य किं प्रयोजनं वदन्ति तर्हि?
यदि तत्र तकारः ऋत् इति यदि तकारः वर्तते तर्हि तकारस्य किं प्रयोजनम् इति प्रति आक्षेपः क्रियते। तेन पृष्टं तकारे किं प्रयोजनम् इति पृष्टे सति यैः आक्षेपः कृतः तैः तेभ्यः पुनः एतैः पृच्छति किमिति, अथ किं तकारे तकारे किं प्रयोजनम् यदि असन्देहार्थात् तत्र तकारः पठ्यते इति भवन्तः वदन्ति तर्हि दकारः अपि असन्देहार्थः इति वदामः। सम्यक् वा? यदि असन्देहार्थः तकारः तर्हि दकारः अपि असन्देहार्थः इति वदामः। अस्तु, यदि तकारः मुखसुख इत्युक्ते उच्चारणसौकर्यार्थं तकारः भवद्भिः पठ्यते इति वदन्ति वा, तर्हि दकारमपि तदर्थं पठामः इति वयं वदामः। भवतां पक्षे तकारस्य यत् प्रयोजनं तदेव अस्माकं पक्षेऽपि दकारपठनस्य प्रयोजनम् इति समाधानम्। स्पष्टम्? आम् आचार्य। आम्। अग्रे प्रदीपम्। समासद्वयवादी तं प्रत्याह अथ किं तकार इति तव केवल बहुव्रीहिवादिनः निष्प्रयोजनं तपरत्वं ऋकारस्य अनन्त्वात् भिन्नकालानां ग्रहण अप्रसंगात् गुणानां च अभेदकत्वात् प्राप्त्यर्थाभावात् अथ तव असन्देहार्थो वा मुखसुखार्थो वा तकारः एवं मम दकारः इत्यर्थः। तित्स्वरितम् इत्यत्र भाष्येण अस्य विरोधः तत्र हि तिदिति प्रत्ययग्रहणं चेदितम् इह माभूत् दिव उत द्युभ्यामिति ततो दित्वाश्रयेण दित्वाश्रयेण प्रत्याख्यातं तपरसूत्रे च दकारः दकारश्चर्त्वभूतो चर्त्वभूतः। चर्त्वभूतः निर्दिश्यते तेन तत्कालस्य ग्राहको दकारः इत्युक्तम् इह च दकाराभ्युपगमेन लवादिदोषः परिहृतः अत्राहुः थकारस्थानिकः धकारस्थानिकः वा दकारः अत्र विवक्षितः कस्तर्हि दकारः इति। इदानीं प्रतिपकारः वदति इदं प्रतिबन्धिसमाधानभाष्यम् इति यद्वर्तते तत्र केन तद् उच्यमानमस्ति इति चेत् समासद्वयोऽपि यः स्वीकरोति बहुव्रीहिमपि यः स्वीकरोति तत्पुरुषमपि उभयवादी इदानीम् इदं वदनस्ति तकारे किं प्रयोजनम् इति आक्षेपं कुर्वन् अस्ति। अतः प्रतिपकारः तदेव प्रतिज्ञां करोति समासद्वयवादी तं प्रत्याह तं प्रति येन किं दकारे प्रयोजनम् इति पृष्टं तं प्रति समासद्वयमपि यः अङ्गीकरोति सः पृच्छति किमिति अथ किं तकारे इति अथ तकारे किं प्रयोजनम् इति पृच्छति। सम्यक् वा? किमर्थम् एवं पृच्छते इत्युक्ते तत्र तपरत्वस्य किमपि प्रयोजनं न वर्तते इति आक्षेपः तेषां। किमर्थं प्रयोजनं नास्ति तपरस्य इति चेत् पश्यन्तु ऋकारः यः वर्तते सः अण्वर्णः वा? आम्। अ इ उण् प्रथमणकारेण तत्र प्रत्याहारः। न प्रथम नकारेण तर्हि न। सम्यक्। यदि ऋकारः न अण् यतः ऋकारः न अण् तस्मात् भिन्नकालानां तत्र ग्रहणप्रसङ्गः एव नास्ति। यः अण् सः खलु स्वसवर्णान् गृह्णाति। आम्। तर्हि ऋकारस्य अनण्त्वात् भिन्नकालानां ग्रहणप्रसङ्गः एव नास्ति तर्हि पुनः कुतः तप्रकरणं तत्र वक्तव्यम्? आचार्य अण् तु परेण नकारेण खलु? इन् परेण नकारेण किल? नास्ति, पूर्वेण नकारेण। अ इ उण् किन्तु इत्यत्र सूत्रे तु अ हा इ उण् इति सूत्रे पूर्वणकारेण प्रत्याहारः। आम्,
किन्तु अयुण् इति सूत्रस्य सर्वत्रापि विषये वदति वा सर्वत्रापि परणकारः। किम् आचार्य न सूत्रे अ इ उण् इति सूत्रे नकारः पूर्वेण नकारेण तत्र प्रत्याहारः, तद् भिन्नस्थाने यत्र अण् गृह्यते तत्र सर्वत्रापि परणकारेण प्रत्याहारः भवति। आम् अवगतं वा? तर्हि अत्र इदानीम् अ इ उण् इत्यत्र तु ऋकारः न गृह्यते। सम्यक् यदि तत्र ऋकारस्य ग्रहणम् अण्त्वेन न क्रियते तर्हि तत्कालस्य अन्ये भेदाः नैव गृह्यन्ते। क्षम्यतां, तत्कालस्य इति न वक्तव्यं, क्षम्यतां, भिन्नकालानां ग्रहणं नास्ति तत्र इदानीम्। आचार्ये तर्हि अत्र हा, यः अण् अस्ति सः अणुदित् सवर्णस्य च प्रत्ययः तत्र अस्ति, सः अण् नास्ति खलु? सत्यम्। सः अण् नास्ति तर्हि अणुदित् पूर्वणकारे। सवर्णस्य च प्रत्ययः इत्यनेन सूत्रेण एव खलु सवर्णग्राहकत्वम् उच्यते। आम् तर्हि परणकारेण एव खलु? नास्ति, अणुदित् सवर्णस्य च प्रत्ययः इत्यत्र अण् प्रत्याहारः पूर्वणकारेण। परणकारेण खलु आचार्य? न न न न, अतः एव खलु दोषः। परणकारेण इति एव वयं व्याख्यानतो विशेषप्रतिपत्तिः नहि सन्देहादलक्षणम् इति परिभाषायां पठितवन्तः खलु आचार्य? स्पष्टम् अत्र लिखिते पश्यन्तु, बहु प्रदीपं पश्यन्तु, तत्र केवल बहुव्रीहिवादिनः निष्प्रयोजनं तपरत्वं ऋकारस्य अनण्त्वात् भिन्नकालानां ग्रहण अप्रसंगात्। ऋकारस्य अणत्वं नास्ति इत्येव उच्यमानम्। अस्तु आचार्य। अस्तु, तर्हि इदानीं किं जातम् इति चेत् तत्र बहुव्रीहिपक्षः नाम बहुव्रीहिसमासः येन स्वीक्रियते तस्य पक्षे तपरकरणस्य किमपि प्रयोजनं नास्ति। किमर्थं तपरकरणस्य प्रयोजनं नास्ति इति चेत् ऋकारस्य अणत्वाभावात् भिन्नकालानां ग्रहणं नैव प्राप्तम् इति कृत्वा तत्र पुनः तद्वारणार्थं तपरकरणं वक्तव्यमिति नास्ति। तर्हि तपरकरणं व्यर्थमेव इति जातं तत्पक्षे। सम्यक् तदेव तत्र वदति, तव केवल बहुव्रीहिवादिनः निष्प्रयोजनं तपरत्वम्। किमर्थं? ऋकारस्य अनण्त्वात् भिन्नकालानां ग्रहण अप्रसंगात्। स्पष्टमेतावत्? भिन्नकालानां ग्रहणं प्राप्तं चेत् तद् निवृत्त्यर्थं तपरकरणं कर्तव्यं। तत्कालस्य केवलं ग्रहणं भवति इति एतदर्थं, भवतु इत्येतदर्थं। परन्तु अत्र तु इदानीं भिन्नकालानां ग्रहणं नैव प्राप्तम् इति कृत्वा तद्वारणार्थं पुनः किं न कर्तव्यमस्ति, तपरकरणमपि वक्तव्यमिति नास्ति इति सिद्धम्। तर्हि येन बहुव्रीहि समासः तत्र स्वीक्रियते तपरः इत्यत्र, ताः परः क्षम्यताम्, एवं ताः परः यस्मात् सः इति यः येन बहुव्रीहिः स्वीक्रियते तस्य तत्र किं नास्ति, तपरकरणस्य प्रयोजनं नास्ति इति साधितम्। एतावत् स्पष्टं वा? आमाचार्य। आम्। इदं ज्ञायते वा? गुणाः भेदकाः गुणाः अभेदकाः इति पक्षद्वयमस्ति इति ज्ञायते वा? न ज्ञायते। एकवारं वदतु। एकवारम् आम्। गुणाः इत्युक्ते अनुनासिक निरनुनासिक अथवा तु उदात्त अनुदात्तादयः गृह्यन्ते। अकारम् एकं स्वीकुर्वन्तु। आम्। अकारस्य ह्रस्वदीर्घप्लुत इति भेदेन भेदत्रयमस्ति। ह्रस्वदीर्घप्लुत अनुनासिक निरनुनासिक इत्येवं षड्भेदाः उच्यन्ते। सत्यं खलु? आम्। तर्हि एते एव तत्र गुणाः इति अर्थात् उदात्तादयः। पुनः तत्र यदि उदात्तः ह्रस्वः अकारः, उदात्तः दीर्घः अकारः, उदात्तः प्लुतः अकारः इति एवम् अस्माभिः तत्र भेदाः गृह्यन्ते। सत्यं खलु? आम्। तर्हि ये उदात्तादयः गुणाः सन्ति ते क्वचित् भेदं जनयन्ति इति कैश्चित् स्वीक्रियते, कैश्चित् उच्यते उदात्तादयः भेदं न जनयन्ति इति।
उदात्तः अपि अकारः एकः एव अनुदात्तः अपि अकारः एकः एव इति यैः उच्यते तेषां पक्षे गुणाः अभेदकाः अर्थात् गुणाः भेदं न जनयन्ति अकारः भिन्नः भिन्नः इति तत्र न गृह्यते इत्यर्थः उदात्तः अपि अकारः एकः एव अनुदात्तः अपि अकारः एकः एव तेषां पक्षे यैः गुणाः अभेदकाः इति पक्षः स्वीक्रियते तेषां पक्षे सम्यक् आम् परन्तु यैः गुणाः भेदकाः इति पक्षः स्वीक्रियते तेषां मते तु उदात्तादयः भेदं जनयन्ति ह्रस्वः अकारः भिन्नः दीर्घः अकारः भिन्नः अनुदात्तः अकारः भिन्नः उदात्तः अकारोऽपि भिन्नः सम्यक् एवम् तर्हि तत्र परस्परं षड्भेदाः गृह्यन्ते इति अभेदपक्षः षड्भेदाः केवलं गृह्यन्ते परस्परं भेदाः न गृह्यन्ते इति भेदपक्षः सम्यक् वा परस्परं न भिद्यन्ते इति भेदपक्षः हाँ परस्परं न भिद्यन्ते इति न परस्परं न गृह्यन्ते इति न गृह्यन्ते इति आम् अस्तु अनुनासिकः हाँ न गृह्यन्ते इति हम्म। अनुनासिकः आकारः भिन्नः अनुनासिकः आकारः भिन्नः इति एवं परस्परं यत्र तेषां ग्रहणं नास्ति तत्र भेदपक्षः यत्र तु ह्रस्वदीर्घप्लुत अनुनासिक निरनुनासिक इति षड्भेदाः सन्ति तत्र षड्भेदाः अपि परस्परं यत्र गृह्यन्ते तत्र अभेदपक्षः यत्र परस्परं ग्रहणं नास्ति न गृह्यन्ते तत्र किं भेदपक्षः इत्येवं भेदगुणाः भेदकाः गुणाः अभेदकाः इति पक्षद्वयमस्ति तत्र यः गुणाः अभेदकाः इति पक्षः तस्मिन् पक्षे तपरकरणम् तर्हि अत्र इदानीम् अस्तु एकः प्रश्नः पक्षद्वयेपि तपरकरणम् अपेक्षितं वा ये भेदं न स्वीकुर्वन्ति तेषां कृते न आवश्यकता अस्ति खलु भेदपक्षे अपेक्षितं वा तर्हि न आम् इति एव मम कथनस्य आशयः भवति किमर्थम् अपेक्षितं विपरीतमस्ति वा न वदन्तु वदन्तु न जाने अहम् उक्तवती किन्तु गुणाः अभेदकाः हाँ गुणाः अभेदकाः इति पक्षे तपरकरणम् अपेक्षितम् इति वा तत्र न अपेक्षितम् गुणाः गुणाः भेदं न अभेदकाः जनयन्ति खलु हाँ गुणाः भेदं यदि न जनयन्ति तर्हि सर्वेषां ग्रहणं भवति खलु तत्र आम् तर्हि तत्र तपरं न आवश्यकं सर्वोऽपि अकारः एकः एव खलु न आवश्यकं वा अपेक्षितं वा आचार्य ते सर्वा यदि ते सर्वेषां वर्णानां कृते तत्र भेदः एव नास्ति तर्हि कथं भेदः तु अस्ति एव नास्ति यः उदात्तः आकारः यः अनुदात्तः आकारः सर्वोऽपि एकः एव उदात्त अनुदात्त इति तत्र यः गुणः सः गुणः इदानीम् अकारे भेदं न जनयति अस्तु तर्हि सः आकारः एकः एव जातः खलु उदात्तः वा भवतु अनुदात्तः वा भवतु आम् आम् सत्यम् आम् तर्हि इदानीं सर्वे सर्वे सर्वोऽपि अकारः गृहीतः न तु केवलं तत्कालस्य तावदेव ग्रहणं न भवति अभेदपक्षे अपि तु सर्वविधः अपि अकारः गृहीतः भवति गुणाः अभेदकाः इति पक्षे सत्यं वा तर्हि किं गुणाः अभेदकाः इति पक्षे तपरकरणम् अपेक्षितं वा इति चेत् न तत्रापि अवश्यं षड्भेदानां तु ग्रहणं भवत्येव खलु आम् तत्र न अपेक्षितम् अवगतम् आचार्य तर्हि इदानीं पक्षद्वयेपि वस्तुतः तपरकरणम् अर्थात् न अपेक्षितम्
इति जातम्। अवगतं वा? हा, आम् गुणाः भेदकाः इति आचार्य स्वीक्रियते चेत् तत्र तत्पक्षे पश्यन्तु, ऋकारः अण्वर्णः एव न इति कृत्वा तस्य अन्ये भेदाः नैव प्राप्ताः, भिन्नकालानां ग्रहणं नैव जातम्। सत्यम्? आचार्य एतत् सिद्धान्तं ऋकारस्य नास्ति, एषः सिद्धान्तः नास्ति न, केवलं समाधानमस्ति न? हा, समाधानम् इत्युक्ते अवश्यम् अङ्गीकर्तव्यमेव। अस्तु आचार्य, कृपया। पश्यन्तु, तर्हि किं जातम् इत्युक्ते इदानीं यत्र ऋकारस्य अनन्तत्वात् भिन्नकालानां ग्रहणं न प्राप्तम् इति कृत्वा अन्येषां निवृत्त्यर्थं तपरकरणं न अपेक्षितम् इति उक्तम्। अस्तु, तर्हि गुणाः अभेदकाः इति पक्षे तस्य प्रयोजनं वर्तते वा इति चेत् नास्ति। गुणाः अभेदकाः इति पक्षेपि तपरकरणं न अपेक्षितमस्ति, यतः तेषु अपि षड्भेदानां ग्रहणम् अवश्यं भवत्येव इति कृत्वा तपरकरणं तत्पक्षेपि न अपेक्षितम् इति जातम्। अतः तत्र प्रतिपकारः पङ्क्तिं लिखति, गुणानां च अभेदकत्वात् प्राप्त्यर्थ अभावात् तपरकरणं न कर्तव्यम् इत्यर्थः। स्पष्टम्? किञ्चित् विषयः क्लिष्टः इव भासेत, इतोपि एकवारं आम् यदि अभ्यासः क्रियते चेत् तदनन्तरं स्पष्टं भवेत् इति चिन्तयामि। आम् आम् आचार्य, निश्चयेन। अग्रे अग्रे पुनः प्रतिपकारः लिखति, अथ तव असन्देहार्थः वा मुखसुखार्थः वा तकारः, भवता यदि तकारः असन्देहार्थम् अथवा तु उच्चारणसौकर्याय पठ्यते इति उच्यते, तर्हि मम पक्षेऽपि दकारः तदर्थमेव। अतः लिखति, अथ तव असन्देहार्थः वा मुखसुखार्थः वा तकारः एवं मम दकारः इत्यर्थः। स्पष्टम्? आम् अग्रे तत्र तित्स्वरितम् इति एकं सूत्रमस्ति, ज्ञायते खलु? आम् तित् यः आचार्य, प्रत्ययः सः टित् श्रुतिसंज्ञकः, प्रत्ययस्य स्वरितं, हा, आदिस्वरः स्वरितस्वरः उदात्त क्रियते। त्वरित भवति। सत्यं हम्म, वा? आम् पश्यन्तु, तित्स्वरितम् इत्यनेन तित् प्रत्ययस्य स्वरितस्वरः विधीयते। तत्र ऋत् इत्यत्र तकारः न वर्तते, ऋदोरपि इत्यत्र, अपि तु दकारः वर्तते इत्युक्तम्। सत्यं खलु? हम्म? ऋदोरप् इत्यत्र तकारः नास्ति, अपि तु दकारः वर्तते इति उक्तं। सत्यं खलु? तर्हि तत्र इदानीं तपरस्तत्कालस्य इति सूत्रस्य प्रसक्तिः नास्ति इति जातम्, तकाराभावात्। अवगम्यमानं खलु? आम् आचार्य। आम् किं पश्यन्तु, किं ऋदोरप् इत्यत्र ऋत् इति तकारः न पठितः, अपि तु दकारः पठितः। यदि तत्र दकारः, तर्हि तपरस्तत्कालस्य इति सूत्रस्य प्रसक्तिः तत्र नास्ति। तर्हि ऋदोरप् इत्यत्र ऊकारस्यापि कार्यं भवति इति सिद्धं तत्र इदानीम्। स्पष्टम्? अर्थात् दीर्घादपि उकारात् अप्रत्ययः सिद्ध्यति इति जातम्। किन्तु भाष्ये किमुच्यते, तित्स्वरितम् इति दः परः यस्मात् इत्यपि तत्र वदन्ति। पश्यन्तु, भाष्ये किमुक्तमस्ति, तित्स्वरितम् इति सूत्रे तः केवलं तात् परः तपरः इत्यर्थः केवलं न स्वीक्रियते, दः परः यस्मात् सोऽपि अयं तपरः इत्यनेन तत्र स्वीक्रियते। तत् कथम् इति तु अग्रे स्पष्टं भविष्यति। एतावत् केवलम् अस्माभिः ज्ञातव्यं वर्तते यत् तत् तित्स्वरितम् इत्यत्र यथा दकारस्य ग्रहणं तथैव दकारस्यापि ग्रहणं कृतम्। तर्हि प्रकृते दकारः इति कृत्वा उकारेण ऊकारस्यापि ग्रहणं भवति इति कृत्वा इदानीं भाष्येण विरुद्धं स्यात् खलु इदम्। ज्ञातं वा किमपि?
किम् अन्तिमा पङ्क्ति किमस्ति आचार्य? अन्ते किमुच्यते इत्युक्ते तत्र तित्स्वरितम् इत्यत्र भाष्ये तित्स्वरितम् इति दः परः यस्मात् इत्यपि तैः पक्षः स्वीक्रियते। केवलं तः परः तावदेव तपरः न, दः परः यस्मात् सोऽपि तपरः इत्यनेन उक्ते इति भाष्ये उच्यते। अस्तु आचार्य, अस्तु। तत्र चर्त्वेन निर्देशः इति स्वीक्रियते। अस्तु वा? यथा तः परः यस्मात् सहाय्यं तपरः तथैव दः परः यस्मात् सोऽयमपि तपरः इत्यनेन उच्यते इति तत्र भाष्यम्। तर्हि प्रकृते दकारः वर्तते इदानीं रुदोरप् इत्यत्र। दकारः इति कृत्वा तत्र इदानीम् उकारेण ऊकारस्यापि ग्रहणं भवति इति भवद्भिः यदुच्यमानं तद् भाष्येन विरुद्धं जातं खलु। आम्। यतः भाष्ये किमुच्यते यथा तः परः तथैव दः परः अपि तपरत्वेन गृह्यते, तर्हि तत्र तत्कालस्य केवलं ग्रहणं भवति इति भाष्ये प्रतिपादितम्। परन्तु आम्, भवद्भिः अवगतम्। इदानीम् उच्यमानं वर्तते यत् अत्र ऋदोरपि इत्यत्र तावत् दकारः वर्तते न तकारः। तर्हि दकारः अस्ति इति कृत्वा यथा ह्रस्वान्ताद् तत्र अप्रत्ययः विधीयते तथैव ऊकारान्तात् दीर्घादपि अप्रत्ययः सिद्ध्यति इति भवद्भिः यदुच्यमानं तद् भाष्येन विरुद्धं खलु। आम् आचार्य, अवगतम्। तदेव तत्र अग्रे लिखति इति स्वरितम् इत्यत्र भाष्येनास्य विरोधः इति विरोधः दर्श्यते तत्र। अवगतः वा कथं विरोधः इति? एतावत् स्पष्टं स्यात् इति चिन्तयामि अहम्। समाधानं वदामि वा अथवा एतावत् आदौ चिन्तनं कुर्मः अनन्तरम् अग्रे श्वः गच्छामः वा? इत्युक्ते अनन्तरं द्वन्द्वः न स्यात्। आम् आचार्य, योग्यम्। श्वः एकवारं स्पष्टं चिन्तनं कृत्वा आगच्छामः वा? अनन्तरं यस्य समाधानं वदामि, यतः अन्यथा पुनः द्वन्द्वः भवेत् तत्र। आम् आम् आम्, कृपया रेकार्डिङ्ग् स्थापयतु। एतावत् भवतु तर्हि अद्य अग्रिमं श्वः अनुवर्तयामः। अस्तु वा? अत्र समापयामः वा तर्हि? आम् आम् आचार्य। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादः। धन्यवादः।